अस्तु वयम् आरम्भं कुर्मः। आम् महोदय, अस्तु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। अद्य वयं पञ्चमपाठस्य पुनस्मरणं कुर्मः। चतुर्थपाठपर्यन्तम् अभवत्। अद्य पञ्चमपाठं वयं स्वीकुर्मः। अत्र आरम्भे एक महत् वाक्यमस्ति, क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे। क्रियासिद्धिः सत्त्वे भवति महतां न उपकरणे। कथं पश्यामः चेत् एक चित्रं रचयितुं सामग्र्यः आवश्यकः। तत्र कूर्चः, अनन्तरं भिन्न रङ्गवर्णाः, तन्निमित्तं चूर्णं वा पेस्ट् वा, अनन्तरम् अत्र फलकं, एतत् सर्वम् आवश्यकं। एतत् सर्वं भवति चेत् चित्रं भवति वा? न, चित्रं भवति किन्तु द्रष्टुं न शक्नुमः। अतः एक उत्तमचित्रं भवति चेत् तत्र चित्रकारस्य सामर्थ्यम् अस्ति, तस्य कृपा अस्ति, ईश्वरस्य कृपा भवतु, बुद्धिः भवतु, सामर्थ्यं भवतु, किमपि एक विषयः अस्ति, सत्त्वम् अस्ति। तेन कारणेन सः उत्तमतया एकचित्रं रचयितुं शक्नोति। अन्ये जनानां कृते समानसामग्र्या वयं दद्मः चेदपि ते तादृशम् एक उत्तमं चित्रं रचयितुं न शक्नुवन्ति। अत्र भेदः कुत्र भवति? भेदः स्वस्य सत्त्वे भवति। सत्त्वम् इत्युक्ते स्वस्य बुद्धिः अथवा सामर्थ्यं, कौशल्यं, नैपुण्यं, तेन कारणेन एव एतत् साध्यं भवति। रचनं भवति, चित्रस्य रचनं भवति। अतः तदेव अत्र महत्वाक्ये उक्तमस्ति, क्रियासिद्धिः सत्त्वे भवति। यत्किमपि केवलम् अत्र चित्रस्य उदाहरणं दत्तवान्। चित्रं भवतु अथवा एक निर्माणं भवतु, विमानस्य निर्माणं भवतु, अथवा जङ्गमदूरवाण्याः निर्माणं भवतु, अथवा गृहस्य निर्माणं भवतु, किमपि भवतु, एक निर्माणकार्यं भवति चेत् अतः पाककार्यं भवतु, सर्वं तद् क्रियासिद्धिः केन कारणेन भवति इत्युक्ते यः करोति तस्य अथवा तस्याः सत्त्वकारणात् भवति, तस्य सामर्थ्यात्, बुद्धिकारणात्, कौशलात् भवति। तत्र सामग्र्यः सन्ति इति कारणात्, उपकरणानि सन्ति इति कारणात् तद् कार्यं सिद्धिः न भवति। तद् वयं सर्वे जानीमः। यदा माता पाकं करोति चेत् सम्यक् भवति। अन्य कोऽपि पुत्री इदानीं पाकं न जानाति, अतः पुत्रः तु पाकं न जानाति, पुत्रः एक क्वथितं करोति चेत् तत्र रुचिः विना अन्य सर्वं भवति, कटुः भवति अथवा लवणं भवति, सर्वं भवति, किन्तु रुचिः न भवति। कारणं किं? समानसामग्र्या एव, किन्तु करणे अत्र सामर्थ्यं, कौशलम् आवश्यकं, तदेव अत्र वदति। अनन्तरम् अद्य वयं लोट् लकारविषये पुनस्मरणं कुर्मः। लोट् इत्युक्ते वयं जानीमः, तु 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 एव लोट्। प्रातःकाले माता किं करोति? लघुबालकः भवति, बालकः भवतु अथवा बालिका भवतु, उत्तिष्ठतु, दन्तधावनं करोतु, अनन्तरं देवं नमतु, क्षीरं पिबतु, देहाभ्यासं करोतु, स्नानं करोतु, विद्यालयं गच्छतु, पठतु, आगच्छतु, दूरदर्शनं न पश्यतु, सर्वं तु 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 वदति। तथैव लोट्, प्रार्थना, आज्ञा। अतः तत् वयं पठितवन्तः, बालकः पठतु, बालकाः पठन्तु, अनन्तरम् अहं पठामि,
वयं पठामः अत्र अधिकप्रयोगः नास्ति सामान्यतया 90% प्रथमपुरुषे एव भवति मध्यमपुरुषे अपि अधिकं न भवति उत्तमपुरुषे अपि न भवति केवलम् अत्र प्रथमपुरुषे एकवचनं बहुवचनं तद् अस्माकं अभ्यासे भवति चेत् पर्याप्तमेव पठतु पठन्तु भवान् आगच्छतु भवन्तः आगच्छन्तु भवती आगच्छतु भवत्यः आगच्छन्तु भवत्यः उपविशन्तु भवत्यः गायन्तु भवती गायतु तादृशं एतत् प्रेरणा भवतु अथवा आज्ञा भवतु सेवकः भवति चेत् आज्ञा सेविका भवति आज्ञा शीघ्रं शुद्धं करोतु इति सेविकां वयं वदामः तत्र आज्ञा भवति अत्र एकः महापुरुषः अथवा ज्येष्ठः आगच्छति आगच्छतु उपविशतु तत्र प्रेरणा भवति आज्ञा न भवति अतः किन्तु तद् सन्दर्भानुसृत्य एव प्रेरणा वा आज्ञा वा इति भवति नो चेत् अत्र सन्दर्भे एव समानपदमेव आगच्छतु उपविशतु कृपया करोतु अथवा करोतु सर्वं आज्ञा अपि करोति एव अनन्तरं प्रेरणा अपि करोति एव अस्तु अत्र कानिचन वाक्यानि वयं पश्यामः बालकः लिखतु सः वदतु एषः धावतु ये सर्वं पुस्तके अस्ति सेवकः वस्त्रं प्रक्षालयतु ये सर्वम् एकवचने अस्ति प्रथमपुरुषे एकवचने अयं प्रश्नं पृच्छतु अयम् इत्युक्ते एषः एषः प्रश्नं पृच्छतु पितामहः काशीं गच्छतु स बहु इच्छा अस्ति काशी गन्तव्यम् इति पितामहः काशीं गच्छतु इदानीं बहुवचनं नटाः नृत्यन्तु नटः नृत्यतु नटाः नृत्यन्तु ते वसन्तु सः वसतु ते वसन्तु कर्मकरः आगच्छति स्थलं नास्ति अतः किं भवति अत्र अस्माकं एकः लघु प्रकोष्ठः अस्ति तत्र सेवकः पृष्ठभागे एकः प्रकोष्ठः अस्ति तत्र वसतु भवान् तत्र वसतु भवन्तः वसन्तु सः वसतु ते वसन्तु अहं गच्छामि अत्र तत्पूर्वम् अन्य एकमस्ति ते वसन्तु भिक्षुकाः अटन्तु भिक्षुकः अटतु भिक्षुकाः अटन्तु वृषभाः चरन्तु वृषभः चरतु वृषभाः चरन्तु छात्राः प्रश्नं पृच्छन्तु इदानीं पश्यतु वाक्यानि अत्यन्तं सुलभानि ईदृशवाक्यानि वयं मौखिकं कुर्मः चेत् उच्चारणं कुर्मः चेत् भाषा भवति सम्भाषणं कर्तुं शक्नुमः छात्राः प्रश्नं पृच्छन्तु सर्वे गीतं स्मरन्तु वैद्याः औषधं यच्छन्तु वैद्यः औषधं यच्छतु वैद्याः औषधं यच्छन्तु महिलाः आभरणानि पश्यन्तु क्रीणन्तु इति न उक्तं महिलाः आभरणानि पश्यन्तु महिला आभरणानि पश्यतु महिलाः आभरणानि पश्यन्तु अनन्तरं मध्यमपुरुषे त्वं यूयं त्वं गच्छ बहु सुलभं तु निष्कासयतु त्वं गच्छ त्वं लिख त्वं पठ त्वं खाद त्वं कुरु इति रूपाणि भवन्ति अत्र त्वं गच्छ त्वम् उत्तिष्ठ त्वं क्षीरं पिब त्वं भिक्षां यच्छ त्वं सत्यं वद इदानीं बहुवचने यूयं यूयं वदत त्वं वद यूयं वदत एक तकारः योजयतु तावदेव प्रथमतकारः त्वं वद यूयं वदत त्वं लिख यूयं लिखत त्वं गच्छ यूयं गच्छत त्वं धाव यूयं धावत ईदृशं भवति त्वं पश्य यूयं पश्यत त्वं नम यूयं नमत इति पश्यति सुलभमेव अनन्तरम् उत्तमपुरुषे अत्रापि द्विवचनं त्यक्तमस्ति पठन्तु किन्तु अधिकसम्भाषणे न भवति अत्र अभ्यासम् अनन्तरं कर्तुं शक्नुवन्ति किन्तु इदानीम् अस्माकं दृष्टिः फोकस् एकवचनं बहुवचनं तत्रापि प्रथमपुरुषे एव भवति चेदेव पर्याप्तं मध्यमपुरुषे ज्ञानं भवतु परीक्षासमये कदाचित् पृच्छन्ति अनन्तरम् उत्तमपुरुषे अपि ज्ञानं भवतु अत्र किं भवति गच्छामि उत्तमपुरुषे मी नी भवति अहं गच्छामि अहं पठामि अहं पठामि
ईदृशं कुत्र भेदः अस्ति इति वयं मस्तके स्थापयामः चेत् पर्याप्तं। नी स्थाने नी भवति तावदेव, अन्य किमपि न भवति। यदा वर्तमानकाले पठामि भवति, अत्र लोट् मध्ये पठामि, तत्र गच्छामि भवति, अत्र गच्छामि, वदामि भवति वदानि, नी स्थाने नी तावदेव। अहं पत्रं लिखामि, अहं गच्छामि, अहं पाठं पठामि, पठामि पठामि भवति, नी स्थाने नी। ईदृशं वयम् अभ्यासं कुर्मः चेत् बहु सुलभं भवति, कष्टमेव न भवति। अनन्तरं बहुवचने वयं, तत्तु वयं जानीमः। वयं पिबाम, सामान्यतया वर्तमानकाले किं भवति, वयं पिबामः विसर्गः भवति, अतः विसर्गं निष्कासयतु। विसर्गं निष्कासयति चेत् लोट् भवति। वयं पिबाम, वयं गच्छाम, वयं गायाम, वयं हसाम, वयं धावाम, वयं पाठयाम, वयं स्मराम, वयं न विस्मराम। एतत् सर्वं अत्र लोट् उत्तमपुरुष बहुवचने। अत्र उत्तमपुरुष बहुवचने लोट् कुत्र भेदः? वर्तमानकाले गच्छामः पठामः इति विसर्गः अस्ति, विसर्गस्य निष्कासनं भवति चेत् तत्र लोट् रूपं भवति। अस्तु, अनन्तरम् इदानीम् अत्र वयं प्रश्नं पृच्छाम, वयं गीतं गायाम, वयं नगरं गच्छाम, वयं देशं रक्षाम, सर्वम् अहं रक्षामि, वयं रक्षाम, वयं रक्षामः तत्र भवति। अहं रक्षामि, वयं रक्षामः, अहं रक्षामि, वयं रक्षाम लोट् मध्ये। अनन्तरं वयं ग्रामं प्रविशाम लोट् मध्ये। लोट् लोट् इत्युक्ते प्रेरणा आज्ञा, पुनः पुनः प्रेरणा आज्ञा, बहु अधिकश्वासः गच्छति, लोट् बहु सुलभं भवति। वयं दुर्गुणान् त्यजाम। अनन्तरम् अत्र ये सर्वं क्रियापदानि एतानि सर्वाणि अत्र परस्मैपदी पदानि। इदानीम् आत्मनेपदी मध्येपि वयं पश्यामः। आत्मनेपदी मध्येपि किं भवतु? वन्दतां वन्देतां वन्दन्तां, वन्दस्व वन्देतां वन्दध्वं, वन्दै वन्दावहै वन्दामहै। पूर्वं वयं पठितवन्तः तादृशमेव। बालकः गच्छतां, बालकः लिखताम् इति भवति। बालकः भाषतां, बालकः संस्कृतेन भाषतां, बालिका हसतां, बालिका धावतां, तदेव रूपम्। अतः सः भाषतां, बालः रसं स्वदतां, स्वदतां तत्र अपेक्षया आस्वादताम् इति बहु सुलभम्। आस्वादनम्, आस्वादतां। खगः आकाशे डयतां, खगः कम् इत्युक्ते आकाशः, तत्र गच्छति इति कारणात् खगः, के मध्ये गमनम्, अतः खगः पक्षी, पक्षी। खगः आकाशे डयतां। सः कष्टं सहतां, कष्टं सहते वर्तमानकाले, लोट् मध्ये सहतां। गुरुः छात्रान् परीक्षतां, भवान् उत्सहतां, बालः चित्रम् ईक्षताम्, ईक्षणम्, ईक्षताम्, ईक्षते, ईक्षताम्। कर्मकरः यततां, कर्मकरः यतते, प्रयत्नः यतते, कर्मकरः यतते, कर्मकरः यतताम्। कार्यं कष्टम् इति वदति चेत् यजमानः वदति यतताम्। दीपः प्रकाशतां, दीपः प्रकाशते, दीपः प्रकाशताम्। अनन्तरं बहुवचने यततां यतन्तां, डयतां डयन्तां, सहतां सहन्तां, नकारः योजनीयः। ते स्पर्धन्तां, स्पर्धतां स्पर्धन्तां। जनाः पण्डितं श्लाघन्तां, जनः श्लाघतां, जनाः श्लाघन्तां। श्लाघनं तमिळ्भाषायामपि अस्ति। ऊहतां, छात्रः इदानीम् उत्तरं न जानाति परीक्षा मध्ये, छात्रः किं करोति, किमपि उक्ति। छात्रः ऊहतां, छात्रः ऊहते, छात्रः ऊहतां, छात्राः ऊहन्तां। सर्वे मोदन्तां, सर्वः
मोदतां सर्वे मोदन्तां सर्वः सर्वौ सर्वे अलसाः न पलायन्तां भवन्तः मा किद्यन्तां भवान् न किद्यतां भवन्तः न किद्यन्तां महिलाः न लज्जन्तां महिला न लज्जतां महिलाः न लज्जन्तां कार्याणि वर्धन्तां कार्यं वर्धतां कार्याणि वर्धन्तां भवत्यः न त्वरन्तां त्वरतां त्वरा वेगेन गच्छति त्वरतां न त्वरन्तां छात्राः पुनः यतन्तां यततां छात्रः पुनः यततां परीक्षा मध्ये सम्यक् न लिखितवान् अथवा अभ्यासः सम्यक् न भवति अतः अध्यापकः किं वदति पुनः यततां बालकः पुनः यततां बालकः पुनः यतन्ताम् अस्तु अत्र पुनः मध्यमपुरुषे क्षमस्व परस्मैपदी मध्ये गच्छ एव भवति गच्छतु स्थाने गच्छ गच्छ त्वं लिख त्वं वद तादृशं भवति अत्र किं भवति त्वं क्षमस्व स्व योजनीयं त्वं क्षमस्व त्वं यतस्व त्वं कष्टं सहस्व आत्मनेपदी भवति चेदेव अत्र परस्मैपदी भवति चेत् ईदृशरूपं न भवति स्व इति न योजनीयं त्वं त्रायस्व त्रायते त्रायस्व स्पर्धते त्वं स्पर्धस्व अत्र स्पर्धतां बालकः स्पर्धतां त्वं स्पर्धस्व इति भवति बहुवचने यूयं स्पर्धध्वं बालकः बालकाः स्पर्धन्तां बालकः स्पर्धतां बालकाः स्पर्धन्तां त्वं स्पर्धस्व यूयं स्पर्धध्वं यूयं स्पर्धध्वं यूयं सहध्वं त्वं सहस्व यूयं सहध्वं बालकः सहताम् अथवा बालिका सहतां बालिकाः सहन्ताम् यूयं स्पर्धध्वं यूयं यथध्वं एत इति रूपं भवति यूयम् ऊहध्वं बालकः ऊहतां बालकाः ऊहन्तां त्वम् ऊहस्व यूयम् ऊहध्वम् उत्तमपुरुष अत्र ऐ एव भवति अहं वन्दै अहं भाषै अहम् ऊहै इति ऐकार आगच्छति अहम् ऊहै अहं भाषै अहं वर्धै अहं यतै इति भवति अनन्तरं वयं यतामहै वयं स्पर्धामहै वयं वर्धामहै वयं ऊहामहै वयं सेवामहै वयं ईक्षामहे एतत् सर्वं भवति वयं परीक्षामहे अत्र रूपम् एकवारं वदामि अत्र पुस्तके दत्तमस्ति परस्मैपदी गच्छतु गच्छतां गच्छन्तु गच्छ गच्छतं गच्छत गच्छानि गच्छाव गच्छाम अत्र प्रेरणा लोट् आत्मनेपदी मध्ये वन्दतां वन्देतां वन्दन्तां वन्दस्व वन्देतां वन्दध्वं वन्दै वन्दावहै वन्दामहै अत्र विभक्ति अस्ति विभक्ति द्वितीया विभक्ति मध्ये किं वयं जानीमः बालकः क्षीरं पिबति बालकः किं पिबति बालकः क्षीरं पिबति घटः अस्ति महिला घटम् आनयति महिला किम् आनयति महिला घटम् आनयति चित्रं पश्यति अथवा ग्रामः अस्ति पुरुषः ग्रामं गच्छति एतत् सर्वं द्वितीयाविभक्ति ग्रामं गच्छति ग्रामः अस्ति ग्रामं गच्छति लेखनी अस्ति अहं लेखनीं क्रीणामि अत्र नाटकं चलति अहं नाटकं पश्यामि श्लोकः सम्यक् अस्ति बालकः श्लोकं वदति बालकः श्लोकं स्मरति इति द्वितीया विभक्ति भवति अत्र पुनः
रामः माता रामम् आह्वयति, राम तस्य नाम, अथवा बालकः माता बालकम् आह्वयति, बालकः क्रीडति, माता बालकम् आह्वयति द्वितीयाविभक्ति। अनन्तरं बहुवचने बालकान्, माता बालकान् आह्वयति। स्पष्टं? वृक्षान्, वृक्षं पश्यति, वृक्षान् पश्यति। घटः अस्ति, युवकः घटं क्रीणाति, युवकः घटान् क्रीणाति। अकारान्तपुल्लिङ्गे इम् स्थाने आन् भवति। पर्वतः पर्वतान्, समुद्रः समुद्रान्, पुरुषः पुरुषान्, युवकः युवकान्। अध्यापकः युवकं पृच्छति, अध्यापकः युवकान् पृच्छति, बहुवचनम्। अनन्तरम् अत्र इकारान्त हरिः, एक बालकस्य नाम हरिः इति चिन्तयतु। अध्यापकः हरिं प्रश्नं पृच्छति। अनन्तरम् अध्यापकः अत्र एस् हरि पि हरि के हरि सर्वं हरि। अध्यापकः हरीन् पृच्छति। राजा कविं पृच्छति, राजा कवीन् पृच्छति, कविं कवीन्, हरिं हरीन्। अनन्तरम् उकारवदे गुरुः, राजा गुरुं पृच्छति, राजा गुरून् पृच्छति। अन्ते अकारः श्रूयते, गुरुं गुरून्। बालकः गुरुं नमति, बालकः गुरून् नमति, बालिका गुरुं किं भवति, गुरुं पश्यति, गुरून् पश्यति। अनन्तरं स्त्रीलिङ्गे किं भवति, सीता, सीता सीते सीताः, सीतां सीते सीताः। बालिकाम् आह्वयति, माता बालिकाम् आह्वयति, इमेव योजनीयं, बालिका बालिकाम् आह्वयति, माता बालिकाः आह्वयति। बालिका एकवचनं, बालिकाम् एकवचने माता बालिकाम् आह्वयति, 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 माता बालिकाः आह्वयति। सीता सीते सीताः, सीतां सीते सीताः। अकारान्त स्त्रीलिङ्गे। अनन्तरम् अत्र मतिं, मतिं पृच्छति, मती इति, अथवा अन्य कोऽपि इकारान्त ह्रस्व भवति चेत् तदेव मतिः अस्ति चेत् मती मतिं, मतीः। अनन्तरं नदी, नदीं पश्यति, नदीः पश्यति, नदीः पश्यति। अत्र एका नदी अस्ति, अन्य एका नदी अस्ति, अन्य एका नदी अस्ति, मध्ये उपरि पर्वते तिष्ठति चेत् नदीः अहं पश्यामि, अहं नदीं पश्यामि, अहं नदीं पश्यामि, अहं नदीं पश्यामि, अहं नदीः पश्यामि स्त्रीलिङ्गे। अनन्तरम् अहं धेनुं, धेनुं पालयामि, अहं धेनुं पालयामि, अहं धेनूः पालयामि, अहं धेनुं पालयामि, अहं धेनुं पालयामि, अहं धेनुं पालयामि, अहं धेनूः पालयामि। अत्र पुल्लिङ्गे इन् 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 श्रूयते, अत्र स्त्रीलिङ्गे इन् नकारः न श्रूयते, अत्र विसर्गः श्रूयते, विसर्गः श्रूयते। अनन्तरं पितरम्, अत्र ऋकारान्त अत्र दत्तमस्ति, बालकः पितरं नमति, पितरं नमति, पितॄन् नमति, बालकः पितॄन् नमति। अनन्तरं बालकः मातरं नमति, बालकः मातृः नमति, मातृः। अत्र नकारः स्त्रीलिङ्गे न भवति, विसर्गः भवति अन्ते बहुवचने। यदा कथम् अस्माभिः पठनीयम् इत्युक्ते अत्र कीदृशभेदः अस्ति, सर्वदा एक टेम्प्लेट् भवति। पुल्लिङ्गे ईदृश टेम्प्लेट् वा, अत्र पश्यामः चेत् अकारान्ताभिः बहुवचने इन्नेव भवति, रामान्, बालकान्, अध्यापकान्, सेवकान् इन् भवति। अनन्तरं हरीन्, मुनीन्, कवीन्,
ईकारादपि नकारः अन्ते श्रूयते। अनन्तरं गुरून्, शम्भून्, एतत् सर्वम् इन् भवति। अतः अन्यथा एकवचने इम् एव भवति। बालकं पृच्छति, हरिं पृच्छति अथवा गुरुं पृच्छति, समानम् एव श्रूयते। ईदृशं मस्तके स्थापयतु, बहु सुलभं भवति। अनन्तरं नपुंसकलिङ्गे समानमेव भवति। वनं वने वनानि, वनं वने वनानि। प्रथमाविभक्तिमध्ये यत् अस्ति तथैव द्वितीयाविभक्तिमध्ये अस्ति। वनं समीपे अस्ति, युवकः वनं गच्छति। प्रथमं वनं समीपे अस्ति, तत्र वनं प्रथमाविभक्ति। युवकः वनं गच्छति।
किमपि कष्टमस्ति चेत् अस्मान् पृच्छतु। महिलाः अध्यापिकाः अध्यापिकाः अपि किमान् पृच्छतु इति वदति। अस्मान् पुल्लिङ्गे अपि अस्मान् एव, स्त्रीलिङ्गे अपि अस्मान् एव, बहुवचने। अनन्तरं मध्यमपुरुषे किं भवति? मध्यमपुरुषे त्वां प्रथमाविभक्ति त्वं पुरुषादि। मध्यमपुरुषे त्वं त्वां सर्वं मध्यमपुरुषे अस्ति। मध्यमपुरुषे प्रथमाविभक्ति त्वं, त्वं युवां यूयं, त्वां युवां युष्मान्, त्वां अध्यापकः त्वां पृच्छति, अध्यापकः युष्मान् पृच्छति, त्वां युष्मान्। युष्मान् बहुवचने भवति, त्वाम् एकवचने भवति। पुनः तत्र त्वां भवतु युष्मान् भवतु, तत्र पुल्लिङ्गे अपि त्वां युष्मान्, स्त्रीलिङ्गे अपि त्वां युष्मान्, अत्र भेदः न भवति। अस्तु, अग्रे गच्छामः। अग्रे एतत् सर्वम् उक्तवान्। अन्ये केचन विषयाः अपि सन्ति। यदा बालकः चित्रं लिखति, बालकः किं लिखति? बालकः चित्रं लिखति। अत्र चित्रं कर्म भवति, अतः द्वितीयाविभक्तिमध्ये अस्ति। चित्रं सम्यक् अस्ति, तत्र चित्रं प्रथमाविभक्तिमध्ये अस्ति। बालकः श्लोकं वदति, किं वदति? बालकः श्लोकं वदति, अतः श्लोकः श्लोकं भवति। तद् कर्म इति कारणात् द्वितीयाविभक्तिमध्ये भवति। तस्य प्रथमाविभक्ति किं भवति? श्लोकः। श्लोकः बहु सम्यक् अस्ति। अस्तु, अनन्तरं यदा अदि इति एक उपसर्गं योजयामः चेत् तत्र द्वितीयाविभक्ति भवति। गुरुः वने वसति। गुरुः कुत्र वसति? गुरुः वने वसति। गुरुः वनम् अधिवसति। समान अर्थ एव, किन्तु वसति स्थाने अधिवसति इति वदति चेत् वने न भवति, वनं। गुरुः वने वसति, गुरुः वनम् अधिवसति। वने सप्तमी, इदानीं वनं द्वितीयाविभक्ति भवति। केन कारणेन? अधि इति अस्ति इति कारणात्। अधि भवति चेत् तत्र अधिवसति, अधितिष्ठति। मुनिः न अधितिष्ठति। कुत्र अधितिष्ठति? मुनिः वनं ग्रामम् अधितिष्ठति। इदानीं मुनिः ग्रामे तिष्ठति, सप्तमी। मुनिः कुत्र तिष्ठति? मुनिः ग्रामे तिष्ठति। मुनिः ग्रामम् अधितिष्ठति। समानार्थः अधि इति अस्ति इति कारणेन यत्र अधि भवति तत्र द्वितीयाविभक्तिप्रयोगः भवति। अतः ग्रामम् अधितिष्ठति। अनन्तरं परितः, अभितः, उभयतः इति यदा पदानां प्रयोगः भवति तदा पुनः तत्र द्वितीयाविभक्ति भवति। इदानीं शर्करा अस्ति, शर्करां परितः पिपीलिकाः भवन्ति। एकः गुरुः अस्ति, गुरुं परितः शिष्याः तिष्ठन्ति। परितः समानार्थः अभितः, गुरुम् अभितः शिष्याः तिष्ठन्ति। शर्कराम् अभितः पिपीलिकाः सन्ति। अभितः, इदानीं श्रीलङ्काम् अभितः सागरः अस्ति, श्रीलङ्काम् अभितः समुद्रः अस्ति। श्रीलङ्कां परितः समुद्रः अस्ति। द्वीपः, द्वीपं परितः समुद्रः अस्ति। द्वीपम् अभितः समुद्रः अस्ति। अभितः परितः समानार्थः। उभयतः मार्गः अस्ति, मार्गम् उभयतः वृक्षाः आसन्, इदानीं नास्ति। मार्गम् उभयतः, पूर्वकाले मार्गः अस्ति चेत् मार्गस्य दक्षिणभागे अनन्तरं वामभागे च मार्गम् उभयतः वृक्षाः आसन्। इदानीं मार्गम् उभयतः आपणाः सन्ति। मुनुस्वामी मार्गम् उभयतः आपणाः सन्ति। उभयतः एक आरक्षकः, मार्गम् उभयतः आरक्षकाः तिष्ठन्ति। केन कारणेन एकं मन्त्री आगच्छति, मन्त्री आगच्छति इति कारणात् उभयतः, मार्गम् उभयतः
आरक्षकाः तिष्ठन्ति अस्ति वा अनन्तरं विना विना भवति चेदपि द्वितीया विभक्ति भवति विना भवति चेत् द्वितीया विभक्ति भवति तृतीया विभक्ति भवति पंचमी विभक्ति अपि भवति अत्र द्वितीया विभक्ति पाठः इति कारणात् द्वितीया विभक्ति जलं विना मीनः न जीवति आहारं विना कोऽपि न जीवति एषां लेखनीं विना अहं कथं लिखामि उपनेत्रं विना अहं सम्यक् द्रष्टुं न शक्नोमि सम्यक् विना द्वितीया विभक्ति स्वीकरोतु भोजनं विना किं करोमि अस्तु अध्यापकं विना वर्गे कोलाहलः एव भवति अध्यापकः नास्ति चेत् अध्यापकं विना वर्गे कोलाहलः एव भवति छात्राः शब्दं कुर्वन्ति अध्यापकं विना छात्राः शब्दं कुर्वन्ति विना अस्तु इदानीं किञ्चित् अभ्यासं वयं पश्यामः आरम्भे उदाहरणमस्ति 11 पुटः पुटसङ्ख्या 11 सः गृहं गच्छति अत्र किम् अत्र लोट् मध्ये परिवर्तनं करोतु अत्र वर्तमानकाले अस्ति सः गृहं गच्छति लोट् मध्ये परिवर्तनं करोतु सः गृहं गच्छतु इदानीम् अहम् अनन्तरं बालः पाठं पठतु अत्र दत्तमस्ति बालाः पाठं पठन्ति तत्र कोऽपि वदतु तस्य परिवर्तनं करोतु बालाः पाठं पठन्ति लोट् मध्ये परिवर्तनं करोतु बालाः पाठं पठन्तु उत्तमम् उत्तमं पितामहः कथां वदति पितामहः कथां वदतु वदतु पितामहः कथां वदतु अनन्तरं त्वं फलं खादसि त्वं फलं खादतु तावदेव खाद एव त्वं फलं खाद त्वं फलं खादसि वर्तमानकाले अस्ति लोट् प्रेरणा मध्ये त्वं फलं खाद तावदेव अहं क्रीडामि अहं क्रीडामि तावदेव मी नी भवति क्रीडामि वयं चित्रं पश्यामः वयं चित्रं पश्यामः उत्तममेव अग्रे गच्छामः पुत्रः रसं स्वदते पुत्रः रसं स्वदताम् इदानीम् अत्र आत्मनेपदीरूपाणि पूर्वं परस्मैपदी वयं दृष्टवन्तः आत्मनेपदी इदानीं जनः धीरं श्लाघते जनाः अहं परिवर्तनं जनाः भवति चेत् जनः भवति चेत् जनः धीरं श्लाघताम् जनः एकवचनं जनाः बहुवचनं श्लाघन्ते किं श्लाघन्ते वा श्लाघताम् इदानीं लोट् इदानीम् अस्तु अहम् अत्र यत् भवन्तः पुस्तकं पश्यन्ति एतदेव वदामि जनाः धीरं श्लाघन्ते तस्य परिवर्तनं करोतु जनाः धीरं श्लाघन्ताम् तस्य एव एकवचनवाक्यं वदतु जनः धीरं श्लाघताम् बहु उत्तमम् अनन्तरं चोराः पलायन्ते बहु एकवचनं चोरः पलायताम् बहु उत्तमं त्वं स्पर्धसे यत् वाक्यं वदामि तद् वर्तमानकाले अस्ति त्वं स्पर्धसे तदेव अत्र पुस्तके अस्ति त्वं स्पर्धस्व तस्य बहुवचनं करोतु यूयं स्पर्धध्वम्
उत्तमं यूयं स्पर्धध्वम् ईदृशम् अभ्यासः ईदृशमेव करणीयम् अत्र एकवचनं दत्तं चेत् बहुवचनं करोतु प्रथमपुरुषे दत्तं चेत् मध्यमपुरुषे करोतु मध्यमपुरुषे दत्तं चेत् उत्तमपुरुषे करोतु किमपि परिवर्तनं तदा एव अभ्यासः भवति तदा एव मस्तके सम्यक् तिष्ठति अत्र यत् पुस्तके दत्तं तद् एक तिङ् मात्रेण दत्तमस्ति तदेव पठितवती मम ज्ञानं सम्यक् अस्ति न परिवर्तनं कर्तुं सामर्थ्यं भवति वा यदा परिवर्तनं भवति तदा एव ज्ञानं भवति नो चेत् केवलं रोट् कण्ठस्थीयमेव भवति इत्यर्थः किमपि दद्मः तस्य परिवर्तनं करणीयं स्वसामर्थ्येन स्वबुद्ध्या अस्तु अहं मोदे वयं तस्य बहुवचनं वयं मोदामहे उत्तमं त्वं स्पर्धसे तद् वयं दृष्टवन्तः किल अस्तु त्वं लज्जसे त्वं लज्जध्व त्वं लज्जस्व तस्य बहुवचनं त्वं लज्जस्वं यूयं लज्जध्वं बालाः आकाशम् ईक्षन्ते बालाः आकाशम् ईक्षन्ताम् तत्र एकवचनं करोतु बालः आकाशम् ईक्षताम् उत्तमं सस्यानि वर्धन्ते वर्धन्ताम् एकवचनं सस्यं वर्धताम् उत्तमम् एतत् सर्वं भवन्तः अभ्यासं सम्यक् कुर्वन्ति इति कारणात् अग्रे गच्छामः अत्र पुनः शर्करा परितः पिपीलिकाः शर्करां परितः पिपीलिकाः सन्ति हिमालयः परितः उद्यानम् एकवाक्यं वदतु पदत्रयम् अस्ति हिमालय परितः उद्यानम् एकवाक्यं वदतु अहं वदामि किल द्वादश हिमालयं परितः उद्यानम् अस्ति चोरः उभयतः आरक्षकाः उभयतः आरक्षकाः सन्ति उत्तममेव अनन्तरम् आहारः विना मानवः न जीवति आहारं विना मानवः न जीवति उत्तमं चन्द्रः विना आकाशः न शोभते चन्द्रं विना आकाशः न शोभते इदानीं पार्वती कैलासे वसति इदानीम् अधि उपयुज्य वाक्यपरिवर्तनं करोतु पार्वती कैलासम् अधिवसति बहु उत्तमं सन्यासी कुटीरे तिष्ठति सन्यासी कुटीरम् अधितिष्ठति सर्वे वदन्तु एकैक टर्न् कृत्वा कति छात्राः सन्ति अत्र कति सन्ति अद्य वर्गे 7 एव वा 8 वा अस्तु सर्वे मुखम् उद्घाटयन्तु एका भगिनी वदति चेत् अन्य भगिनी अपि वदन्तु अन्य पुरुषाः अपि वदन्तु अस्तु अग्रे गच्छामः अग्रे सर्वम् अत्र व्यावहारिकशब्दाः तत्सर्वं भवन्तः पठितुं शक्नुवन्ति अनन्तरं प्रहेलिका अस्ति विष्णोः का वल्लभा देवी लोकत्रितयचारिणी वर्णावाद्यन्तिमौ दत्वा कः शब्दः तुल्यवाचकः वर्णौ आदि अन्तिमौ तत्सर्वं सन्धि विच्छेदं कुर्मः चेत् वयं ज्ञातुं वर्णावाद्यन्तिमौ इत्युक्ते वर्णौ आदि अन्तिमौ तदेव सन्धि विच्छेदं कुर्मः चेत् तादृशं मिलति अत्र विष्णोः का वल्लभा वल्लभा इत्युक्ते प्रिया विष्णोः का वल्लभा सा देवी अनन्तरं लोकत्रितयचारिणी लोकत्रयं स सञ्चारणं करोति लोकत्रितयचारिणी अनन्तरं वर्णौ आदि अन्तिमौ दत्वा कः शब्दः तुल्यवाचकः तुल्यवाचकः इति समानं भवति तोलनं तुल्य अतः इदानीं
उत्तरं किं? समान एव, तुल्यते समान, मध्ये मा अस्ति, मा लक्ष्मीस्य अन्य नाम मा, मा इत्युक्ते लक्ष्मी। अनन्तरं पूर्वम् एक अक्षरं योजयतु, परे एक अक्षरं योजयतु तद् दत्तमस्ति। वर्णौ इत्युक्ते वर्णद्वयम्, आदिमध्ये एकवर्णः अन्ते एकवर्णः योजयति चेत् तुल्यवाचकः, तुल्य समान इति। अतः मा अपि मध्ये लक्ष्मी अस्ति, तावदेव। उत्तरं समान। अनन्तरं सरस्वती, सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। तत् सर्वं वयं जानीमः। नमस्ते शारदे देवी काश्मीरपुरवासिनी, त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे। सर्वं सम्बोधनमस्ति अत्र। अनन्तरं संस्कृतवाङ्मयपरिचयः। अनन्तरं कथा अस्ति, कथा विद्यायाः महत्त्वम्। एकं नगरम् आसीत्, तत्र रामः सोमः इति मित्रद्वयम्, एकः धनार्जनं करोति, अन्ये एकः विद्यार्जनं करोति। अतः द्वयोः प्रतिगमनम्, अत्र चोरः आगच्छति, सर्वधनं चोरयति। किन्तु येन विद्यार्जनं कृतवान् तस्य तु किमपि चौर्यं न भवति, भवितुं न अर्हति एव। अतः यदा नगरम् आगच्छति तदा राजा, यः पण्डितः विद्यार्जनं कृतवान् सः पण्डितः एव, विद्यार्जनं कृतवान् इति कारणात् तस्य सः मन्त्री भवति। एषः धनिकः सर्वधनं चौर्यं जातम् इति कारणात् तस्य सेवकः भवति। अतः यदा आर्जनं कुर्मः चेत् धन आर्जनस्य अपेक्षया विद्यार्जनं श्रेष्ठकरम् इति अत्र कथायाः महत्त्वम्। अत्र रामः किम् इच्छति? रामः विद्याम् इच्छति। अनन्तरं कः धनम् इच्छति? सोमः। सोमः धनम् इच्छति। मित्रद्वयं कुत्र अगच्छत्? विदेशं। मित्रद्वयं तदेव कथायाम् अस्ति। मित्रद्वयं विदेशम् अगच्छत्। रामः सोमः च किम् अकरोत्? विदेशे रामः विद्याभ्यासं अकरोत्, सोमः धनसम्पादनम् अकरोत्। राजा रामं किम् अवदत्? त्वं मन्त्रिस्थाने तिष्ठ इति राजा रामम् अवदत्। अनन्तरं सङ्ग्राह्य व्यवहारः, स्म। स्म अपि तद् वयं पठितवन्तः। स्म, स्म इत्युक्ते भूतकालं नयति। यदा स्म प्रयोगं कुर्मः तदा क्रियापदम् अत्र वर्तमानकाले भवितव्यं। वर्तमानकाले प्रथमपुरुषे भवतु, मध्यमपुरुषे भवतु, अथवा उत्तमपुरुषे भवतु, एकवचने भवतु, द्विवचने भवतु, बहुवचने भवतु, चिन्ता मास्तु। किन्तु स्म पूर्वम् अत्र वर्तमानकालस्य एव क्रियापदं भवितव्यं। यदा वर्तमानकालस्य क्रियापदात् परं स्म योजयामः चेत् तद् भूतकालं प्रति नयति। बालकः पठति, बालकः पठति स्म। बालकः पठति चेत् इदानीं वर्तमानकाले, बालकः पठति स्म इत्युक्ते भूतकाल अर्थे भवति। बालकः पठति, पठितवान्। बालकः अपठत्, बालकः पठति स्म, समान। त्रिविधा वयं वक्तुं शक्नुमः। बालकः पठितवान्, बालकः अपठत्, बालकः पठति स्म। बालकाः पठन्ति स्म। बालकाः पठन्ति वर्तमानकाले, स्म योजयतु, बालकाः पठन्ति स्म। तादृशं स्म योजयतु भूतकालं प्रति। अतः सर्वदा स्म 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 न योजयामः। तदा शिक्षकः वा अध्यापकः किं चिन्तयति? एषः केवलं वर्तमानकालमेव जानाति, सर्वदा स्म स्म योजयति इति किं करोति? अर्ध अङ्कान् एव ददाति। अतः आवश्यकानुसारं वयं योजयामः, तत्र एव स्थगितं न भवामः। सर्वत्र इतः परम् अहं लङ् एव न पठामि, अहम् अन्य किमपि न पठामि, अहं वर्तमानकालम् उक्त्वा स्व एव योजयामि इति चिन्तनं मास्तु। अनन्तरं त्वं गायसि, त्वं गायसि स्म। वयं वदामः, वयं वदामः स्म, वदामः स्म। वयं सत्यं वदामः स्म, वयम् असत्यं न वदामः स्म। वयम् असत्यं न वदामः, वर्तमानकाले वयम् असत्यं न वदामः। भूतकाले वयम् असत्यं न वदामः स्म। पूर्णतया अत्र वर्तमानकालस्य रूपं लिखित्वा तदनन्तरं स्म योजनीयम्।
अस्तु अनन्तरं लेखननियमः तद् अत्र कुत्र अनुस्वारः भवति कुत्र मकारं कृत्वा स्लाश् करणीयं तदपि वयं दृष्टवन्तः कदा भवति यदा मकारात् परे एक व्यञ्जनाक्षरं भवति चेत् मकारः अनुस्वारः भवति मकारात् परे मकार इति वदामि चेत् मकारः स्लाश् एव मकारः युम् इति अर्थे मकारः युम् एव मकारः मकारात् परे व्यञ्जनं भवति चेत् मकारः अनुस्वारः भवति अनुस्वारः उपरि एक बिन्दुः भवति मकारात् परे एक स्वर अक्षरं भवति चेत् मकारः मकारः एव भवति तस्य परिवर्तनम् अनुस्वार परिवर्तनं न भवति अनुस्वारः भवति तदेव तत्र नासिका उच्चारस्थानं मकारः इत्युक्ते ओष्ठौ अत्र भवति तत्र भवति तावदेव तत्सर्वम् उच्चारणे भेदः भवति अत्र तदेव लिखितमस्ति सा पुस्तकम् आनयति सा क्षीरम् इच्छति जलम् उष्णम् अस्ति अत्र सर्वत्र जलम् उष्णम् अस्ति उष्णं मकार स्लाश् एव भवति केन कारणेन परे अस्ति अकारः अस्ति अतः सर्वम् अत्र भवन्तः पठितुं शक्नुवन्ति अनन्तरं यदा मकारः वाक्यस्य अन्ते भवति तत्र अवसानं भवति तत्र मकारः एव भवति अन्ते अनुस्वारः न भवति एतत् पुस्तकं का लिखित्वा उपरि बिन्दुः न स्थापनीयं तत्सर्वं हिन्दी मध्ये भवितुमर्हति अहं न जाने किन्तु संस्कृते पुस्तकं का म स्लाश् तद् हलन्तचिह्नम् इति नाम अहं स्लाश् इति आङ्ग्लभाषया वदामि भवन्तः अवगच्छन्तु तस्य नाम हलन्तचिह्नं सः नगरं गच्छति अत्र सः नगरं गच्छति मध्ये नगरं मकारः अनुस्वारः भवति केन कारणेन गच्छति ग तो स्वरः नास्ति एक व्यञ्जनम् इदानीं किञ्चित् अभ्यासं कुर्मः वा अहम् अत्र स्म उपयुज्य वाक्यं रचयन्तु अत्र तमिळ् मध्ये दत्तमस्ति पुटसङ्ख्या 19 अथवा 19 वदतु अथवा 19 वदतु द्वयमपि समानमेव अवन् पठितवन्तान् शीघ्रं तस्य स्म उपयुज्य वदतु सा पठति स्म उत्तमं मक्कल् कठिनமாக उழைத்து வந்தனர் जनाः परिश्रमं कुर्वन्ति स्म कुर्वन्ति जनाः परिश्रमं कुर्वन्ति स्म उत्तमम् उत्तमम् अनन्तरं नाங்கள் விளையாடி வந்தோம் वयं क्रीडामः स्म वयं क्रीडामः स्म केवलं स्म एव अत्र विसर्गः नास्ति केवलं स्म स्म एक अव्ययं स्म अनन्तरम् अनुस्वारத்தின் विधिயை கீழுள்ள வாக்கியங்களை பொறுத்து भवन्तः तद् अभ्यासं कुर्वन्तु कुत्र अनुस्वारः कुत्र मकारः अनन्तरम् एक सुभाषितमस्ति आचार्यात् पादमादत्ते पादं शिष्यस्व मयदया पादं स ब्रह्मचारिभ्यः पादं कालक्रमेण च यदा विद्या आर्जनं कथं भवति इत्युक्ते अत्र एतद् वदति किल स्टेक् होल्डर्स् के भवन्ति इत्युक्ते यः विद्या अर्जनं करोति विद्यार्थी एक स्टेक् होल्डर् अन्यः गुरुः अन्य एक स्टेक् होल्डर् सहपाठिनः अन्य एक स्टेक् होल्डर् कालः अतः चत्वारः स्टेक् होल्डर्स् भवन्ति एकपादं स्वीकरोति तावदेव ईदृशम् अवगच्छति श्लोकस्य अर्थः भवति चत्वारः स्टेक् होल्डर्स् भवन्ति अतः एकैकस्य भागः अत्र अथवा प्रयोजनम् एकपादः 25% अतः यत्र विद्या अर्जनं भवति तत्र गुरोः कारणात् 25% शिक्षणं भवति स्वस्य मेधया स्वस्य सामर्थ्येन स्वस्य बुद्ध्या 25% ज्ञानं भवति अनन्तरं सहपाठिनः सन्ति तैः सह सम्भाषणम् एतत् सर्वं कृत्वा तेषां वाक्यानि श्रुत्वा तत्र 25% ज्ञानं भवति अन्य 25 ज्ञानं कालक्रमेण एव भवति झटिति न भवति अनुभवेन स्वस्य बुद्ध्या न भवति अनुभवः भवति कालः आवश्यकः अनुभवार्थं कालक्रमेण भवति इति एव अत्र
सुभाषितकारः वदति आचार्यात् अत्र बहु शब्दः श्रूयते किमर्थम् अहं न जाने अस्तु आचार्यात् पादम् आदत्ते पादं स्वीकरोति आचार्यात् पादम् आदत्ते इति स्वीकरोति पादं शिष्यः स्वमेधया शिष्यः पादं स्वबुद्ध्या स्वीकरोति ज्ञानं पादं सब्रह्मचारिभ्यः सहपाठिनः अत्र एकः गणः भवति चेत् तत्र एकं सामर्थ्यम् अस्ति मिलति अनन्तरं पादकालक्रमेण एव एकः अन्यपादः कालः आवश्यकः पूर्णज्ञानं भवितव्यं चेत् कालस्य आवश्यकता अस्ति अस्तु इदानीम् अग्रे एक किम् अस्ति अत्र आगच्छामः सिறுவன் பாடங்களை படிக்கட்டும் लोट् इदानीं तस्य परिवर्तनं करोति वा 21 पुटे अभ्यासः अस्ति बालः पाठान् पठतु बालः पाठान् पठतु பூனை பாலை குடிக்கட்டும் மார்ஜாரः क्षीरं पिबतु उत्तमं மீனவர்கள் நதிக்கு செல்லட்டும் धीवराः नदीं गच्छन्तु उत्तमं धीवरः नदीं गच्छतु धीवराः नदीं गच्छन्तु புலி மானை சாப்பிடாதிருக்கட்டும் व्याघ्रः हरिणं न खादतु हरिणं न खादतु अथवा மிருகம் न खादतु நாம் திரையரங்கிற்கு செல்வோமாக चित्रमन्दिरं गच्छाम वयं चित्रमन्दिरं गच्छाम वयं गच्छाम लोट् मध्ये நான் ஆலயத்துக்கு செல்லலாமா अहं मन्दिरं गच्छामि किम् अहं गच्छामि किम् अहं मन्दिरं उत्तममेव भवन्तः सम्यक् अभ्यासं कृतवन्तः इति मन्ये கீழேயுள்ள வாக்கியங்களை ஆத்மநேபதி வினைகளை கொண்டு மொழிபெயர்க்கவும் நீ முயற்சி செய் त्वं यतस्व அவர்கள் புத்தகங்களை பரிசீலிக்கட்டும் ते पुस्तकानि परीक्षन्ताम् सीता போட்டியிடட்டும் சீதா ஸ்பர்ததாம் நீ பழங்களை ருச்சி பார் त्वं फलानि खादस्व खादत परस्मैपदी अत्र आत्मनेपदी आवश्यकम् आस्वादस्व आस्वादस्व उत्तममेव நாம் விடையை அனுமானிப்போம் वयम् उत्तरम् ऊहामहै ஊகாமகை बहु उत्तमம் கீழே உள்ள கேள்விகளுக்கு விடையளிக்கும் மகாபாரதத்தில் எத்தனை செய்யுட்கள் உள்ளன 1 lakh 1 லட்சம் இது வதத்து 1 லட்சம் महाभारतस्य பெயர் வர காரணம் என்ன மகத்வாத் மத்வாத் பாரவத்வம் इति वदति अत्र गभीरविषयाः सन्ति महाभारतं व्यासरहस्यं तद् सर्वं can answer in English न अत्र महाभारते श्लोकाः सन्ति तेषु केचन श्लोकाः कठिनाः सन्ति ताः श्लोकाः अत्र व्यासरहस्यम् इति वदामः तत्र कठिनश्लोकाः 800 श्लोकाः महाभारते सन्ति यस्य अर्थ अवगमनं बहु क्लिष्टं भवति तत्र एक अर्थः भवति अर्थस्य अर्थः भवति एतद् एक नेस्लिङ्ग् भवति तत्र अतः तत्सर्वं व्यासरहस्यम् इति वदामः यदा आङ्ग्लभाषया वदति चेत् संस्कृतज्ञानं न भवति इदानीं लघु लघु वाक्यानि इदानीं यदा उक्त्वा तत्र किमपि कष्टमस्ति वा एकपदं भवती न जानाति इति अस्ति वा किल अत्र महाभारते केचन कष्टश्लोकाः सन्ति कठिनश्लोकाः सन्ति क्लिष्टश्लोकाः सन्ति
तेषां नाम व्यासरहस्यम् तावदेव तादृशश्लोकाः अष्टशत श्लोकाः महाभारते सन्ति तत्र एक अर्थः भवति पुनः पठति चेत् अन्य अर्थः भवति पुनः गभीरतया पठति चेत् अन्य एक अर्थः निष्पतति एतत् सर्वं वयं संस्कृतेन वदामः மகாபாரதத்துக்கு கிடைத்துள்ள பெருமை என்ன மகாபாரதம் பஞ்சமோ வேத பஞ்சமோ வேதः வேதன வேதः परीक्षा समये प्रायशः तमिळ् वा आङ्ग्लभाषया वा किञ्चित् अत्र लेखितुम् अनुमतिः मिलति एव यदा प्रवेश परीक्षा मध्ये किञ्चित् अनुमतिः अस्ति किन्तु अत्र अहम् अनुमतिं न ददामि कारणम् अत्र अभ्यासं कुर्मः अनुमतिः मिलति चेत् तत्रैव यदा सामान्यतया लीस्ट् रेसिस्टेन्स् पात् एव वयं स्वीकुर्मः मनोभावः तादृशं भवति अतः वयं तादृशं न कुर्मः अनन्तरम् इदानीं कुत्र गच्छामः महोदय एकः सन्देहः अस्ति चेत् पृच्छतु माता इति पदस्य द्विवचन बहुवचन द्वितीयविभक्ति पदं किं भवति माता इति पदस्य मातृः द्वितीयविभक्ति बहुवचनं द्वितीयविभक्ति एकवचनं मातरं बालकः मातरं नमति बालकः मातृः नमति मातृः विसर्गः तेन पृच्छामि इति पिता पितॄन् भवति माता मातृः भवति निश्चयेन पिता तु पुल्लिङ्गे समानरूपं स्त्रीलिङ्गे न भवति एव अत्र स्त्रीलिङ्गे इन् शब्दः न श्रूयते एव नदीः युवकः नदीं पश्यति युवकः नदीः पश्यति युवकः नदीं तरति युवकः नदीः तरति मातृः भवति मातृः द्वितीयविभक्ति बहुवचने मातृः स्पष्टं अग्रे अत्र कीळे उள்ள வினைகளின் பொருளை எழுதவும் अत्र योजय लिखत इत्युक्ते तत्र वाक्यं करोतु तद् उत्तमं लिखत किं भवितुम् अर्हति तत्र अत्र प्रथमं लिखितम् अस्ति पदम् अस्ति लिखत इति लिखत उपयुज्य एकं वाक्यं वदतु यूयं वाक्यं लिखत न चेत् यूयं लिखत अपि पर्याप्तमेव यूयं लिखत अत्र लिखत भवति चेत् एकमेव पदं भवितुम् अर्हति तद् यूयम् अनन्तरं मध्ये यूयं वाक्यं लिखत यूयं कथां लिखत यूयं कवितां लिखत यूयं रामायणं लिखत किमपि वदतु यूयं गृहपाठं लिखत सर्वं भवितुम् अर्हति किन्तु आरम्भे यूयमेव भवितुम् अर्हति अन्य किमपि न भवति अनन्तरं यच्च त्वं यच्च त्वं वस्त्रं यच्च त्वम् अन्नं यच्च त्वं लेखनीं यच्च किमपि भवतु त्वं यच्च नमत यूयं नमत उत्तमं भाषद्वं यूयं भाषद्वम् उत्तमं वर्धताम् सः वर्धतां बालकः वर्धतां सस्यं वर्धतां सः वर्धतां ते वर्धन्ताम् इदानीं पञ्चमः पाठः समाप्तः भवति अग्रिम शुक्रवासरे षष्ठपर्यन्तं वयं पठितवन्तः पूर्वम् अतः तस्यपि पुनस्मरणमेव भवति अग्रे एव नूतनरीत्या वयं ज्ञानं पठामः इदानीं कथासमयः कथां कथयामि वा आं महोदय
आम् महोदय। आम् आम् अस्तु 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 इदानीं सर्वे म्यूट् कुर्वन्तु शृण्वन्तु एकः गुरुः तस्य आश्रमः अस्ति आश्रमे शिष्यद्वयम् अन्यशिष्याः न सन्ति केवलं शिष्यद्वयं गुरुः देश अटनार्थं गच्छति गुरुः शिष्यद्वयम् आह्वयति वदति इदानीम् अहं देश अटनार्थं गच्छामि वर्षद्वयपर्यन्तम् अहम् अत्र न आगच्छामि वर्षद्वयं यावत् मम बहिः अटनं भवति अतः आश्रमं प्रति अहं न आगच्छामि वर्षद्वय अनन्तरम् अहं निश्चयेन आगमिष्यामि अत्र अहं ददामि सः गुरुः मुष्टिपरिमितानि धान्यानि मुष्टिपरिमितानि बीजानि ददाति कस्मै ददाति प्रथमशिष्यस्य कृते ददाति प्रथमशिष्यस्य कृते मुष्टिपरिमितानि बीजानि ददाति अनन्तरं गुरुः वदति एतानि बीजानि पवित्राणि एतानि रक्षितानि अतः एतत् उत्तरदायित्वं भवतः प्रथमशिष्यः गच्छति स्वीकृत्य गच्छति अनन्तरं द्वितीयं शिष्यम् आह्वयति पुनः सः एतदेव वदति द्वितीयशिष्यमपि वदति अहं बहिः गच्छामि वर्षद्वय यावत् अहम् अत्र आगन्तुं न शक्नोमि मम देश अटनं भवति वर्षद्वय अनन्तरम् अहम् आगमिष्यामि इदानीं मम समीपे बीजानि सन्ति एतानि बीजानि अमूल्यानि पवित्राणि एतानि रक्षितानि अतः अहं भवतः कृते ददामि एतानि भवान् स्वीकरोतु एतेषां रक्षणं करोतु इति उक्त्वा तस्मै अपि मुष्टिपरिमितानि बीजानि ददाति गुरुः गच्छति प्रवासार्थं गच्छति प्रथमः शिष्यः चिन्तयति गुरुणा दत्तानि बीजानि गुरुः उक्तवान् एतानि बीजानि पवित्राणि एतानि रक्षितानि गुरुवचनम् अहं पालयामि अतः सः किं करोति आपणं गच्छति तत्र एक स्वर्णपेटिकाम् आनयति अत्र पूजागृहे स्थापयति स्वर्णपेटिकायां गुरुणा दत्तानि बीजानि पेटिकायां स्थापयति पेटिकायाः पिधानं भवति अनन्तरं तत्र उपरि कुङ्कुमं चन्दनम् इत्यादि अत्र स्थापयति मालां स्थापयति प्रतिदिनं पूजां करोति अनन्तरम् आरतिं करोति सर्वं करोति केन कारणेन पवित्राणि अनन्तरं रक्षितानि गुरुणा दत्तानि अतः पूजां करोति प्रतिदिनं पूजां द्वितीयशिष्यः किं करोति एतानि पवित्राणि गुरुणा दत्तानि अतः एतानि रक्षितानि इति गुरुः उक्तवान् एतेषां रक्षणं करोमि अतः सः किं कृतवान् अत्र क्षेत्रमस्ति कृषिक्षेत्रमस्ति आश्रमः किल आश्रमः तु ग्रामे भवति अत्र सः खननं कृतवान् अत्र जलसिञ्चनं कृतवान् क्षेत्रे अत्र तेषां वपनं कृतवान् बीजानां किञ्चित् मासद्वय अभ्यन्तरे अत्र सस्यानि आगतानि अनन्तरं सस्यानि वर्धितानि तस्मात् पुनः बीजानि आगतानि सस्यानि भवति चेत् तत्र मिलति एव धान्यानि मिलति धान्यानि सङ्गीकृतवान् पुनः तेषां वपनं वर्धनम् इति पूर्वं गुरुणा दत्तानि बीजानि मुष्टिपरिमितानि एव आसन् इदानीं बहु अधिकधान्यानि सङ्गृहीतानि अनन्तरं सः किं करोति पार्श्वे ग्रामः अस्ति ग्रामजनान् आहूय वदति
अत्र गुरुणा दत्तानि उत्तमानि बीजानि सन्ति, पवित्राणि सन्ति। भवन्तः अपि स्वीकुर्वन्तु, स्वक्षेत्रे एतेषां वपनं कुर्वन्तु, अनन्तरं तस्य वर्धनं कुर्वन्तु, तस्य उपयोगः भवन्तः कुर्वन्तु। बृहत् कार्यं भवतु, सर्वत्र गुरुणा दत्तानि बीजानि सर्वत्र भवतु इति दानं करोति। अत्रापि सः स्व आश्रमक्षेत्रेपि तेषां वर्धनं भवति, अन्य ग्रामक्षेत्रेषु अपि तस्य वर्धनार्थं ददाति। इदानीं वर्षद्वयं जातं, गुरुः आगतवान्। गुरुः आगत्य प्रथमं शिष्यं पृष्टवान्, मया दत्तानि मया दत्तानि बीजानि इदानीं रक्षितानि वा इति पृष्टवान्। नमस्कारं कृतवान्। ओ, भवतः दत्तानि पवित्राणि बीजानि अहं रक्षितवान्, आगच्छतु गुरुः इति पूजागृहं स्वीकृतवान्, नीतवान्। पूजागृहे दर्शितवान्, अत्र पश्यतु, सामान्यपेटिका न, स्वर्णपेटिका। अहं स्वर्णपेटिकां क्रीतवान्, अनन्तरं प्रतिदिनम् अहं पूजां करोमि। पश्यतु, पुष्पाणि सन्ति, चन्दनं कुङ्कुमं सर्वं पश्यतु, दीपालङ्कारः सर्वं भवति, पवित्रबीजानि किल इति वदति। अस्तु, तानि मह्यं ददातु, अहं पश्यामि इति वदति। सः इदानीमेव उद्घाटयति वर्षद्वयानन्तरं। यदा वर्षद्वयानन्तरं पेटिकाम् उद्घाटयति, किं भवति तत्र? सर्वाणि बीजानि नष्टानि, दुर्गन्धः आगच्छति, तत्र स्थातुं न शक्नोति, द्वयमपि बहिः आगच्छति, पूर्वं नष्टं जातम्। अनन्तरम् अस्तु भवान् गच्छतु इति उक्त्वा गुरुः द्वितीयशिष्यं प्रति गच्छति। द्वितीयशिष्यः समीपे अपि ईदृशमेव पृच्छति, मया दत्तानि बीजानि इदानीं तेषां स्थितिः का इति पृच्छति। ओ, आगच्छतु गुरु इति नीत्वा अत्र आश्रमं परितः सर्वक्षेत्राणि नयति। तत्र पश्यतु, सर्वत्र सस्यानि, सर्वत्र बीजानि, सर्वत्र धान्यानि। अनन्तरं सः समीपे विद्यमानग्रामं नयति गुरुं, तत्रापि पश्यतु, ग्रामे सर्वत्र इदानीं भवता दत्तानि बीजानि तानि एव इदानीम् अत्र धान्यानि भवन्ति, अत्र सर्वत्र। गुरुः महान् सन्तुष्टः, निश्चयेन। गुरुः द्वितीयं शिष्यं दृष्ट्वा महान्तम् आनन्दम् अनुभूतवान्। अत्र किं जातं? यदा यत्किमपि पवित्रं भवति चेत् तस्य पूजां कुर्मः चेत् उत्तमसेवनं वा। भगवद्गीता बहु पवित्रा गीता अथवा पवित्रः ग्रन्थः, अतः तद् पवित्रं श्रीमान् श्रीकृष्णः स्वयम् उपदेशं कृतवान् इति कारणात् अत्यन्तं पवित्रम्। अतः किं कुर्मः? एकपुस्तकं क्रीणीमः, तत्र एक धनम् अधिकमस्ति चेत् स्वर्णपेटिकाम् आनयतु, नो चेत् तत्रैव पुस्तकं प्रतिदिनम् अर्चनं करोतु, अभिषेकं करोतु, अनन्तरं पूजां करोति चेत् प्रयोजनमस्ति वा? किन्तु तत् पुस्तकं स्वीकृत्य पठतु, एकैकश्लोकं पठतु, भगवान् श्रीकृष्णेन किम् उक्तम् इति जानातु, तदा एव तस्य रक्षणं, तस्य पूजा, तस्य पठनमेव पूजा भवति, पूजा न भवति। अतः इदानीम् अत्र संस्कृतम् अस्ति, संस्कृतं प्राचीनभाषा, संस्कृतम् अत्यन्तं देवभाषा, अनन्तरं गुरूणां भाषा, अस्माकं ऋषीणां भाषा। अतः तस्य सेवनं करोमि। कथं सेवनं करोमि? संस्कृतपुस्तकानि आनीय अहं स्थापयामि, अथवा प्रतिदिनं संस्कृतस्य रक्षणं भवतु, संस्कृतस्य रक्षणं भवतु, हे देव भवान् संस्कृतस्य रक्षणं करोतु इति प्रार्थनां कुर्मः चेत् भवति वा? न। किं करणीयं? वयं संस्कृतेन सम्भाषणं कुर्मः, अन्येभ्यः संस्कृतं पाठयामः, सर्वेषां मुखे संस्कृतं भवतु। यथा तादृशसेवा भवति तदेव पवित्रा सेवा, सा एव उत्तमा सेवा इति कथायाः अर्थः। उत्तमम्। इतः परं कथा समाप्ता। इदानीं 8 निमिषाः सन्ति, 1 वयं समाप्तं कर्तुं शक्नुमः। भवतां किमपि सन्देहः अस्ति चेत् पृच्छन्तु, इदानीं सन्देहनिवारणं करोमि। वपनम् इति पदस्य अर्थः किं? वपनम् वपनम् इति अत्र एकं बीजं भवति चेत् भूमौ यत् करोति तदेव वपनं।
सस्यम् अस्ति, भूमिः अस्ति, अर्थात् खननं करोति, यत् सर्वं स्थापयति, अनन्तरं किं करोति? तत्र वपनं करोति, तदनन्तरं जलसिञ्चनं करोति, मन्दं मन्दं तस्य वर्धनं भवति। वपनम्। आर्जनम् इति पदस्य अर्थः आर्जनम् इत्युक्ते यदा धनसम्पादनं करोति तदेव आर्जनम्। आरम्भे 10 रूप्यकाणि, अनन्तरं 1000 रूप्यकाणि, अनन्तरं 1,00,000 रूप्यकाणि इति वयम् आर्जनं कुर्मः। सम्पादनं कृत्वा तत्र व्ययं न करोति, आर्जनं करोति। आर्जनं तन्निमित्तम् अस्माकं जनाः किमर्थम् अमेरिका देशं गच्छन्ति? अधिकधन आर्जनार्थं गच्छन्ति। अस्तु आर्जनम् अनन्तरं पुण्यार्जनं भवतु। धनस्य अर्जनस्य अपेक्षया विद्यायाः अर्जनं भवतु। अहम् अष्टाध्यायी जानामि, अहं भागवतं जानामि, अहं रामायणं जानामि, अहं संस्कृतं जानामि इति ज्ञानार्जनं भवतु। सन्देहः, विना इति पदस्य प्रयोगं द्वितीयविभक्ति भवति और तृतीय विभक्ति अपि भवति वा? तृतीय विना पदं द्वितीय विभक्तिमपि स्वीकरोति, तृतीय अपि स्वीकरोति, पञ्चमी अपि स्वीकरोति। जलं विना मीनः न जीवति, जलेन विना मीनः न जीवति, जलात् विना मीनः न जीवति। विना मध्ये पूर्वं द्वितीयापि शुद्धं, तृतीयापि शुद्धं, पञ्चमी अपि शुद्धम्। तेन कारणेन परिश्रमेण विना कार्यं न सिद्ध्यन्ति इति श्रुतवान्। सत्यमेव, परिश्रमेण विना कार्यं न सिद्ध्यति। उत्तमम्। परिश्रमात् विना कार्यं न सिद्ध्यति, परिश्रमं विना कार्यं न सिद्ध्यति। भवतः इच्छानुसारं स्वीकरोतु। सामान्यतया अधिकं जलं विना इति वदन्ति, जलेन विनापि वदतु अथवा जलात् विना इति वदतु। एतद् यः भाषणं करोति तस्य इच्छानुसारं अस्माकम् अनुमतिः अस्ति। अनन्तरम् इदानीं कथं चलति पठनं? भवन्तः सर्वे इदानीं वयं यद् सामान्यतया इदानीं वयं द्वितीयसत्रे भवामः। एतद् प्रवेशं समाप्य परिचयं प्रति गमनम् इति एव सामान्यतया भवति। विभक्ति टेबल कंठस्थं करणीयं महोदय। That is the only problem that I am facing. विभक्ति टेबल करोति, कंठस्थीयं विना अपि प्रयत्नं करोतु। वाक्यस्तरे भवतु चेत् उत्तमं भवति। कंठस्थीयम् आवश्यकम् इति न, कंठस्थीयम् इति करोतु। पुनः पुनः पठति चेत् स्वयं कंठस्थीयं भवति। प्रतिदिनं पठामि इति भवतु, कंठस्थीयं भवति। अहम् इदानीम् उपविश्य राम रामो राम रामं रामो रामान् रामेण रामाभ्यां रामैः तादृशं करोति चेत् केचन जनानां सामर्थ्यमस्ति, केचन जनानां सामर्थ्यं न भवति। अनन्तरम् अत्र वदति अहं ज्येष्ठः इति कारणात् कण्ठस्थीयं न भवति। सर्वं तदपि सत्यं। लघुबालकाः शीघ्रं कण्ठस्थीयं कुर्वन्ति, अतः क्लेशः भवति। अतः तस्य एक निवारणं भवति। किम् इत्युक्ते अत्र पुनः पुनः पठतु। अनन्तरम् अस्माकं सर्वं वाक्यस्तरे भवतु, पदस्तरे कष्टं भवति। वाक्यस्तरे भवतु। वाक्यस्तरे भवति चेत् कण्ठस्थीयं विना अत्र वाक्यानि आगच्छन्ति। ग्रामजनाः किमपि न जानन्ति, सम्भाषणं कुर्वन्ति किल, कथं तेषां श्रवणं वदनं सर्वं वाक्यस्तरे भवति, पदस्तरे न भवति। किमपि एक पदम् उक्त्वा तस्य बहुवचनं वदति, अरे बहुवचनं अहं गच्छामि इति वदति, किन्तु सः सहजतया अनन्तरम् आत्मनेपदी अपि किञ्चित् कन्फ्यूसिङ्ग् भवति। तदपि अभ्यासम् आवश्यकम्। सर्वम् अभ्यासं विना किमपि न सिद्ध्यति। सामान्य मार्जनं तदपि एक लघु बालिकायाः हस्ते ददातु, सा अपि मार्जनं कर्तुम् इच्छति। लघु बालिका सा किं करोति, इतः तत्र आनयति, ततः अत्र आनयति, एतत् बहिः न गच्छति। बहिः धूलिः न गच्छति, धूलिः इतस्ततः गच्छति, तावदेव। तद् मार्जनं न। अतः तस्यापि एक
किम् अभ्यासः आवश्यकः किमपि भवतु मस्तके तिलकं स्थापनीयं वा अभ्यासं विना स्थापयति चेत् तत्र वामभागे गच्छति अथवा दक्षिणभागे गच्छति उपरि गच्छति अधः गच्छति मध्ये न तिष्ठति अनन्तरं पुनः तस्य मार्जनं करोतु पुनः अत्र स्थापयतु अतः अनन्तरं मातरं पृच्छतु ईश व्यवहारः वयम् अनुभूतवन्तः किल यदा युवती अथवा बालिका समये एतत् सर्वम् अभ्यासेन एव भवति सर्वम् अभ्यासः कथं भवति सामान्यतया एक सैन्स् अस्ति ते किं वदन्ति इत्युक्ते सहस्रम् इति एका संख्या 100 किलोमीटर् एकः वाहनं चालयति चेत् तस्य सामर्थ्यम् अधिकं भवति इति वदन्ति यावत् पर्यन्तं 100 किलोमीटर् भवता न चालितं तावत् पर्यन्तं जागरूकतया भवतु तादृशमेव अत्र यत्र कुत्रापि चित्रं लिखति वा 100 चित्राणि भवान् लिखितवान् वा अस्तु भवतः बहु सामर्थ्यम् अस्ति 100 वर्गान् चालितवान् वा भवतः पाठने सामर्थ्यम् अस्ति सामान्यतया एक 100 संख्या अतः किमपि वयं 100 वर्षाणि भवितुं न अर्हति 100 वर्षाणि वयं न जीवामः अतः किमपि 100 निमिषाः 100 घण्टाः अध्ययनं भवति चेत् तत्र सिस्टं भवति किमपि एक सीमा स्वयं भवति एव एतत् अत्र बुद्धिमध्ये केमिकल् अस्ति तद् केमिकल् कुत्रचित् शीघ्रं स्वीकरोति कुत्रचित् विलम्बेन स्वीकरोति किन्तु स्वीकरोति एव महोदय कथामन्त्रे भवान् मुष्टिपरिमितानि इति एकपदस्य उपयोगं कृतवान् परिमितानि किं भवति अतः परिमितं सर्वं परिमितं भवति इदानीम् अधिकधनम् अस्ति अहं स्वीकर्तुम् इच्छामि मम स्यूतः नास्ति चेत् अहं किं कर्तव्यं मुष्टिद्वयम् अस्ति मुष्टिपरिमितानि एव अहं नाणकानि स्वीकर्तुं शक्नोमि अनन्तरं मम स्यूतः अस्ति चेत् स्यूतपरिमितानि अहम् आनेतुं शक्नोमि इदानीम् अहम् एक लारी आनयामि चेत् लारी परिमितानि अहं धनम् आनेतुं शक्नोमि एक घटः अस्ति घटः लघुघटः भवति चेत् किञ्चित् जलं भवति घटपरिमितमेव जलं वयम् आनेतुं शक्नुमः ततोपि अधिकम् आनेतुं शक्नुमः वा न अतः परिमितम् इत्युक्ते तावत् एक मापनमेव परिमितम् अत्र उपरि 3000 लिटर्स् जलाशयः अस्ति चेत् तावत् परिमितं जलं भवतः गृहे भवति 10,000 भवति चेत् 10,000 लिटर् परिमितं जलं भवति किमपि नास्ति इति चेत् 200 लिटर् एव जलं भवति परिमितं स्पष्टम् अस्तु इदानीं समयः गतः वयं इदानीं स्थगयामः प्रथमं शान्तिमन्त्रं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः